मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यासीदन्तरिक्षम् शीर्ष्ण्योद्यो समवर्तत पद्भ्यां गोमृत्यश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्ति धारा पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वान् भवति नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि कर्माणि प्रथमान्यासन् ते अनाकं महिमानः सदन्ते यत्र पूर्वे साधुरासन्ति देवाः अध्यः सम्भोधः प्रतिवीरसाः च विश्वकर्मणः समवर्तताति तस्य त्वष्टामिदधूपमेति आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् नान्यपन्था विद्यते यनाय प्रजापतिशतृकर्मेणः प्रजायमानो बहुधा विजायते तस्य वीराः परिजानन्ति योनिम् मरीचीनां फलमिच्छन्ति वेदसः यो देवेभ्यः आदवति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋतं ब्राह्मं जनयन्तः देवा अग्रे ततब्रवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवाः संवशे तीर्षते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यासम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वपरमां नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति अतिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यज्ञकिञ्चित् जगत् सर्वं दृश्यते श्रूयते विवा अन्तर्बहिस्ततः सर्वं व्याप्य नारायणस्यः अनन्तमव्ययं कविगं समुद्रेन्द्रं विश्वशम्भुवं पद्मकोशप्रतीकाशकम् उदयं चाप्यधोमुखम् अधो निस्याविदस्यान्तेनाप्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततकं शिलाभिस्तुलं प्रत्याकोशसन्निभं तस्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्नर्विश्वाख्यर्विश्वतोमुखः सोग्रभुक्तिभजन्ति स्कन्नाहारमजकविः यज्ञगोतमदशायीरश्मयः सत्सततः सन्तापयति स्पं देहमापाततलमस्तकः तस्य मध्ये वह्निशिखा हनियोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखेव भास्वरः नीवाशोकवत्तन्नी पीताभाः सतृणोपमा तस्याः शिखायाः मध्ये परमात्मा व्यवस्थितः स ब्रह्म सचिवः सारिसेन्द्रः सोऽक्षरः परमस्वराट् हृदगं मध्यं परमप्रथमं कृष्णपिङ्गलम् ऊर्ध्वरेणुविरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोऽग्नकं वीर्याणि प्रबोधन्ते पार्थिवानिं पुंसियो अस्मादितरं तदस्तं चक्रवाणस्तेदोर्गायो विष्णोर्रागमसि विष्णोः दष्टमसि विष्णोः सप्रे विष्णोः सोऽयसि विष्णोः ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ शान्ति शान्ति शान्तिः नमो भगवते रुद्राय ॐ नमस्ते रुद्राय
निवृतो अने बाहुभ्यामुदते नमः तेजते शिवतमा शिवं बभूवते धनुः शिवाशरव्याय तपतया नो रुद्रमृगय याते रुद्रशिवा धनुरघोरा पापकाशिने हस्तनुवाचन्दमया गिरिचन्दाभिषागिषीः तानिशं गिरिचन्दहस्ते विवर्षस्तवे तां गुरुमायं से पुरुषं जगते यथा न सर्वविद्यलयष्णकं सुमनासत् अद्यवोदयदेवतामोदैव्याभिषेक अहेकशर्वाण्यं प्रयन् सर्वाशयातुधान्यः असौ यस्थाम्रो अर्णवतो प्रस्वमङ्गलः ये तेनानुमृतराजो जक्षिता वैशाखं हेडयीमहे असौ यावसर्पतिनीलग्रीवो विलोहितः उदयनं गोपादशन्नदशन्नदाद्यः उदयनं विश्वाभूतानि चतुर्कामृयादिनः नमो नीलग्रीवाय सहस्राक्षाय विदुषे अथो येन सहत्वानो हन्तेभ्यो नमः याचते हस्ते शवपरातापकवोपा अवदत्यतनस्तवं सहस्राक्षतेषु ते शिशीर्यशल्यानामुकाशिवो न स्मनावला विद्यन्तनप्रपद्यनो विशल्यो बालवाहुमुता अनेशन्नस्येषमः भद्रस्य पुनन्दितिः या देहे धर्मे दुष्टमहस्ते भगोपदेतनुः तया अस्मान् विश्वतस्मयक्मया परिभुजा नमस्ते अस्त्वायुधायानाददाय कृष्णये उभाभ्यामुदते नमो बाहुभ्यां तपदन्वने परिते तन्मनो हेतिरस्मान् प्रणत विश्वतः अतो यदिस्तवारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाय कालाग्निरुद्राय नीलकण्ठाय जयाय सर्वेश्वराय सदाशिवाय श्रीमहादेवाय नमः सेनान्ये दिशां च पतये नमो नमः हरिकेशेभ्यो पशूनां पतये नमो नमः यदृशीमदे पत्तीनां पतये नमो नमः व्याधिनेन्नानां पतये नमो नमः आयोभिवेदिने पुष्टानां पतये नमो नमः ते जगतां पतये नमो नमः अविनेक्षेत्राणां पतये नमो नमः नां पतये नमो नमः आयस्पते वृक्षा पतये नमो नमः वाणिजाय कक्षाणां पतये नमो नमः वारिवस्कृता औषधीनां पतये नमो नमः तीनां पतये नमो नमः तावदे सत्त्वनां पतये नमः नायन व्याधिनेनां पतये नमो नमः निशङ्गिने स्तेनानां पतये नमो नमः तस्कराणां पतये नमो नमः परिवञ्चते स्थायूनां पतये नमो नमः परिचरारण्यानां पतये नमो नमः कृष्णां पतये नमो नमः कुञ्चानां पतये नमो नमः कुञ्चानां पतये नमो नमः दानेभ्यस्तवो नमो नमः नमो नमः विद्याभ्यस्तवो नमो नमः यानेभ्यस्तवो नमो नमः सपद्योजानेभ्यस्तवो नमो नमः सिद्धोधावद्भ्यस्तवो नमो नमः सवापदिभ्यस्तवो नमो नमः सवदिभ्यस्तवो नमः न विविध्यन्तेभ्यस्तवो नमो नमः नमो नमो उत्सवदिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपदिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमः रूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमः शुल्लकेभ्यस्तवो नमो नमः सेनानीभ्यस्तवो नमो नमः गुरुभ्यस्तवो नमो नमः ऋतकालेभ्यस्तवो नमो कुलालेभ्यः कर्मारेभ्यस्तवो नमो नमः निशातेभ्यस्तवो नमो नमः शतृभ्यस्तवो नमो नमः मृगयुक्तेश्वरेभ्यस्तवो नमो नमः श्वभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः शिवाय च पशुपतये च नमो नीलग्रीवाय च नमः नमः व्यक्तकेशाय नमः सहस्र
शतधर्मणे च नमो गिरीशाय च विविक्ताय च नमो मेरुषणाय च शमने च नमो ह्रस्वाय च वामनाय च नमो बृहते